अतः पार्वतीस्तुति। ब्रह्मादय ऊचुः त्वं माता जगतं पितापि च हरः सर्वे इमे बालकाः तस्मात् वच्छेषु भावतः सुरगणे नास्त्यैव ते सम्भ्रमः। मातस्त्वं शिवसुन्दरी त्रिजगतं लज्जास्वरूपायतः तस्मात् त्वं जयदेवी रक्ष धरणिं गौरी प्रसीद स्वनः। त्वमात्मा त्वं ब्रह्म त्रिगुणरहितं विश्वजननी स्वयं भूत्वा योषित् पुरुषविषयाहो जगति च करोष्येवं क्रीडां स्वगुणवशतस्ते च जननीं वदन्ति त्वं लोकाः स्मर हर वर स्वामी रमणीं। त्वं स्वेच्छावशतः कदा प्रतिभवस् यंशेन शम्भुपुमान् स्त्रीरूपेण शिवे स्वयं विहरसि त्रैलोक्यसम्मोहिनी। सैवत्वं निजलीलया प्रतिभवन् कृष्णः कदाचित् पुमान् शम्भुं सम्परिकल्प्य चात्ममहिषीं राधां रमस्यम्बिके। प्रसीद मातर्देवेशी जगद्रक्षणकारिणी विरमत्वमिदानीं तु धरणी रक्षणाय वे। इति श्रीमहाभागवते महापुराणे ब्रह्मायै कृता पार्वतीस्तुति सम्पूर्णम्। ॐ माता पार्वते नमः।